एष रेडियो नेपालः सम्प्रति समाचारः श्रूयन्ताम् प्रस्तोत्री रत्नावली शर्मा। सर्वकारेण बालकुमारी स्थाने भूतायाः युवकद्वयस्य मृत्योः घटनायाः अनुसन्धानाय उच्चस्तरीयायोगं संघटयितुं सहमतिर्धृता वर्तते। सत्ताघटबन्धनस्य शीर्षनेतृषु ह्यः सम्भूतेन विमर्शनेन पूर्वन्यायाधीशस्य अध्यक्षतायाम् उच्चस्तरीयायोगं संघटयितुं सहमतिर्धृतेति प्रधानमन्त्रिणः सचिवालयेन ज्ञापितं वर्तते। मन्त्रिपरिषदः अद्य उपविश्यमानेन उपवेशेन आयोगस्य संघटनस्य विषये औपचारिकः निर्णयः विधीयते। आयोगेन च अद्यतः एव कार्यं प्रारभ्यते इति च प्रधानमन्त्रिणः सचिवालयेन ज्ञापितं वर्तते। तत्पूर्वं ह्यः एव प्रधानमन्त्रिणा पुष्पकमलदाहाल प्रचण्डेन ललितपुरस्य बालकुमारी स्थाने घटितायाः घटनायाः विषये अनुसन्धानाय अनुसन्धानायोगाधिनियमस्य अनुसारेण पूर्वन्यायाधीशस्य अध्यक्षतायाम् उच्चस्तरीयायोगस्य संघटनस्य प्रस्तावं प्रस्तोतुं गृहमन्त्रालयः निर्दिष्टः आसीत्। बालकुमारी घटनायां दैलेख जनपदस्य सुजन रावत, अछाम जनपदस्य वीरेन्द्र शाहस्य मृत्यु आस्तां भौतिक पूर्वाधार यातायात मन्त्रिणा प्रकाश ज्वाला विधेन आरूढे यातायात साधने अग्निदाहश्च विहितः आसीत्। नेपाली कांग्रेस दलेन राष्ट्रिय सभायाः आसन्ने निर्वाचने सत्ताघटबन्धनैः सह सहकार्यं विधाय संयुक्तानां प्रत्याशिनां चयनाय निर्णीतं वर्तते। नेपाली कांग्रेस दलस्य केन्द्रीय कार्यसमितेः उपवेशस्य निर्णयान् सार्वजनिक कर्तुं ह्यः सानेपा वर्तिनी दलस्य केन्द्रीय कार्यालये आयोजिते पत्रकार सम्मेलने दलस्य प्रचार विभाग प्रमुखः मीनबहादुर विश्वकर्मा राष्ट्रिय सभायाः निर्वाचने सत्ताघटबन्धनस्य दलैः सह मिलित्वा निर्वाचने प्रतिस्पर्धितुं निर्णीतमस्तीति अज्ञापयत्। उपवेशेन दलस्य पक्षतः प्रत्याशिनां चयने दले दीर्घकालात् कार्यं विदधानेभ्यः परम् अधुनावधि अप्राप्तवसरेभ्यः जनेभ्यः अवसरस्य प्रदानत्वेन मापदण्डश्च निर्धारितोऽस्तीति प्रमुखः विश्वकर्मा अज्ञापयत्। असैव पौषमासस्य 12 दिवसात् 14 दिवसपर्यन्तम् उपविष्टेन केन्द्रीय कार्यसमितेः उपवेशेन ललितपुरस्य बालकुमारी स्थाने द्वयोः यूनो मृत्योर्घटनायाः सम्बन्धे तथ्यस्य अनुसन्धानाय उच्चस्तरीयायां न्यायिक समितिं संघटयितुं सर्वकारः अभियाचितोऽस्ति। एवमेव उपवेशेन सहकारी संस्था सम्बद्धस्य वञ्चनस्य समस्यां समाधातुं संघीयताया क्रियान्वयनाय आवश्यकान् विधीन् शीघ्रं निर्मातुं जाजरकोट भूकम्पेन क्षतिग्रस्तानां संरचनानां पुनर्निर्माण कार्यं शीघ्रातिशीघ्रम् अग्रे वर्धयितुं च सर्वकारम् अनुरोद्धुं च निर्णीतम् इति प्रचार विभागस्य प्रमुखः विश्वकर्मा अज्ञापयत्। राप्रपा नाम्नो राष्ट्रिय प्रजातन्त्र दलस्य पदाधिकारिणाम् उपवेशेन राष्ट्रिय सभायाः निर्वाचनाय अस्यैव पौषमासस्य 18 दिवसं यावत् प्रत्याशिनां नाम्नां परामर्शनस्य दायित्वं प्रदेश कार्य समितिभ्यः प्रदातुं निर्णीतमस्ति। केन्द्रीय कार्यालये ह्यः उपविष्टेन उपवेशेन प्रत्याशिनां नामनि परामृश्य दलस्य संसदीय समितौ प्रेषयितुं प्रदेश कार्य समित्यै दायित्वं निर्धारितमिति राप्रपा दलस्य प्रवक्ता प्रचार विभाग प्रमुखश्च मोहन कुमार श्रेष्ठ अज्ञापयत्। एवमेव उपवेशेन 2030तम पृथ्वी जयन्तीं विविधैः कार्यक्रमैः आयोज्य समायोजयितुं काष्ठमण्डप ललितपुर भक्तपुर जनपदान् विहाय अन्येषु 74 जनपदेषु केन्द्रीय प्रतिनिधीन् परिचालयितुं निर्णीतमस्तीति प्रवक्ता श्रेष्ठः असूचयत्। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः कथयति मौलिक पर्वोत्सवैः नेपालीषु सामाजिकी धार्मिकी राष्ट्रिया च एकता सुदृढीक्रियते। एतद् विक्रमवर्षीयस्य तमु लोसार पर्वण अवसरे ह्यः काष्ठमण्डपस्य खुला मञ्च स्थाने आयोजिते कार्यक्रमे प्रधानमन्त्री प्रचण्डः सामाजिक धार्मिक स्वास्थ्य जीवनस्य क्षेत्रेऽपि विशेष महत्वयुतैः तमु लोसार प्रभृतिभिः पर्वोत्सवैः राष्ट्रिय एकता राष्ट्रिय हितं च भवत इति प्रावोचत्। प्रधानमन्त्री प्रचण्डः ऐतिहासिक सांस्कृतिक वैज्ञानिक महत्वयुतानां पर्वोत्सवानां प्रवर्धनेन सामाजिक न्यायस्य सुशासनस्य समृद्धेश्च दिशि प्रवृत्तः भवितुं पर्वोत्सवैः सहयोगः प्राप्यते इति विश्वासं व्यक्तवान्। तदवसरे नगरीय विकास मन्त्री सीता गुरुङ बहुजातीय बहुधार्मिक बहुसांस्कृतिक विविधताः नेपालस्य परिचयः सम्पत्च इति प्रत्यपादयत्।
परराष्ट्र मन्त्री नारायण प्रकाश साउद निगदति इस्रायलदेशे हमास समूहेन अपहृतस्य कञ्चनपुरस्य विद्यार्थिनः विपिन जोशिनः सकुशलम् उन्मुक्तये सर्वकारेण प्रयासः विधीयमानोऽस्ति। महेन्द्रनगरस्य शुक्लाफाटा सामुदायिक एफएम रेडियो प्रसारण माध्यमस्य 17 वार्षिकोत्सवस्य अवसरे ह्यः मन्त्री साउद जोशिनः उन्मुक्तये शक्तिराष्ट्रैः सह नैरन्तर्येण संवादः विधीयमानोऽस्ति इति असूचयत्। संस्कृति पर्यटन नागरिकोड्डयन मन्त्री सुदन किराती यूरोपीय संघेन नेपालस्य उड्डयन क्षेत्रस्य कलङ्कसूच्यां स्थापनस्य सम्बन्धे उत्थापितान् प्रश्नान् सम्बोध्य तस्य अक्षरशः पालनायै नेपाल नागरिकोड्डयन प्राधिकरणं निर्दिशति। प्राधिकरणस्य 25तमस्य वार्षिकोत्सवस्य अवसरे ह्यः आयोजिते कार्यक्रमे मन्त्री किराती उड्डयन सुरक्षां प्राथमिकतायां संस्थाप्य यात्री मैत्री वातावरणं निर्माय देशस्य छविं समुन्नतां विधातुम् अन्नरुणत्। जाजरकोट जनपदस्य रामीडाँडा स्थानं केन्द्रबिन्दुं निर्माय दुरापन्नेन भूकम्पेन प्राप्त क्षतिभिः रुकुम पश्चिम जनपदस्य आसन 20 सहस्रै जनैः अस्थाय्यावासं निर्मातुं प्रथमचरणस्य सहयोगवित्तं प्राप्तमस्ति। जनपदस्य षण्णामेव स्थानीयस्तराणां भूकम्प पीडित जनैः प्रथमचरणस्य सहयोगवित्तस्य अन्तर्गतं 25 सहस्राणि रूप्यकाणि प्राप्तानि सन्ति। जनपद व्यवस्थापन कोषात् प्रेषितं प्रथमचरणस्य सहयोगवित्तम् इदानीमपि सहस्रत्रयेण 91 च लाभग्राहिभिः प्राप्तुम् अवशिष्टं वर्तते। जनपदे अधुनावधि 26 सहस्राणां पञ्चाधिकाष्टशतस्य च लाभग्राहिणां प्रहरिणा विवरणं संकलितमस्ति इति जनपद प्रशासन कार्यालयेन ज्ञापितं वर्तते। ग्रेगोरियन पञ्चाङ्गस्य अनुसारेण गतरात्रौ 12 वादनात् ख्रीष्टाब्दस्य 24-उत्तर-2000 नूतनवर्षं प्रारब्धं वर्तते। 24-उत्तर-2000 नूतन ख्रीष्टवर्षस्य स्वागताय 23-2000 ख्रीष्टवर्षस्य प्रस्थापनाय च आविश्वं विभिन्नाः कार्यक्रमाः आयोजिताः वर्तन्ते इति समाचारः।